सर्वेभ्यो नमो नमः। इतः पूर्वं भवन्तः निबन्धविषये जानन्ति। निबन्धस्य भाषां, शैलीं, प्रभागान् अपि पठितवन्तः। इदानीं भवन्तः सङ्गणकस्य परिचयः, संस्कृतभाषासन्दर्भे उपयोगश्च इति विषयकं निबन्धं पठिष्यन्ति। भवन्तः नैके वैज्ञानिकयुगस्य चमत्कारान् परिदृष्टवन्तः, महत्त्वमपि अनुभूतवन्तः। व्यवहारे सामाजिके च सङ्गणकम् अपश्यन् उपयोगं च व्यवहृतवन्तः। सङ्गणकविषये सामान्यज्ञानम् अवर्तन्त। समग्रं विश्वं वैज्ञानिकानां नवीनम् आविष्कारम् अवलोक्य आश्चर्यचकितमिव वर्तते। अद्यत्वे न कोऽपि पक्षो वर्तते यत्र विज्ञानस्य प्रवेशः नास्ति। विज्ञानं सततम् अनुसन्धानेन प्रत्यहं नूतनानाम् आविष्काराणां प्रभावेण मानवस्य सुखसुविधां प्रवर्धयति। विज्ञानः सुविशालानां यन्त्राणाम् अथ च इलेक्ट्रानिक् सूक्ष्मोपकरणानां प्रयोगेण मानवसेवायाम् अहर्निशं प्रयतते। अतएव मानवो यद्यद् इच्छति तत्तद् विज्ञानेन उपस्थाप्यते। विज्ञानेन मानवसुखसुविधासमृद्ध्यर्थं तादृशानि यन्त्राणि निर्मापितानि येन ग्रीष्मकालेऽपि शीतलो वायुः, शरदि च उष्णो वायुः प्राप्येत। नैके वैज्ञानिकयन्त्राणि निर्मितानि यैः मानवजीवने सुकरता स्वाल्पता च जनिता। सङ्गणकस्य आविष्कारो विज्ञानस्य सर्वोत्कृष्टा उपलब्धिः। सङ्गणकः सर्वासु विधासु अपेक्षते। अयं कल्पवृक्षः एव प्रतीयते। यत्किञ्चिदपि कार्यं क्रियते तत्र सङ्गणकस्य आवश्यकता च वर्तते। सङ्गणकं विना विश्वस्य कल्पना अपि कर्तुं न सम्भाव्यते। अस्य गणनाशक्तिः, स्मरणशक्तिः बहुप्रणालीमाध्यमेषु सम्प्रेषणक्षमा च असाधारणा अस्ति। सङ्गणकस्य उपयोगो यन्त्राणाम् आकारप्रकारणनिर्धारणे, भवनानां निर्माणप्रक्रियायां, रोगाणां सूक्ष्मपरीक्षणे विश्लेषणे च, वैज्ञानिके शोधकार्ये, वाणिज्यव्यवसाये, शिक्षाक्षेत्रे, विमानानां दिशानिर्देशे, सञ्चालने च, ऋतुनिर्देशने, ललितकलाक्रियाकलापे, मनोरञ्जनविधौ, बीमा शेयर प्रभृतिषु उद्योगेषु, रेलविमानादिषु आरक्षणकार्ये, ग्रहोपग्रहाणां स्थित्यादेः आकलनाय, दूरसञ्चारक्षेत्रे च दरीदृश्यते। चिकित्साक्षेत्रे शल्यक्रियायां च सङ्गणकेन अपूर्वा क्रान्तिर्विहिता। इण्टर्नेट्, ईमेल्, ई-कामर्स् प्रभृतयः सङ्गणकस्य प्रयोगेण नूतनां क्रान्तिं जनयन्ति। इदानीं सङ्गणकस्य संक्षिप्तपरिचयः। सङ्गणकयन्त्रं चार्ल्स् बेबेज् महोदयेन आविष्कृतम्। अद्यपर्यन्तं नानाविधानि गणकयन्त्राणि आविष्कृतानि। अधुना अस्माकं पुरतः चतुर्थपरम्परीयगणकयन्त्रं वर्तते। अस्मिन् सङ्गणकयन्त्रे विषयाः पूर्यन्ते चेत् इदं यन्त्रं विषयाणाम् अनेकानि रूपाणि प्रदर्शयति। सङ्गणकशब्दः आङ्ग्लभाषायाः गणनार्थकात् कम्प्यूटर्शब्दात् निष्पद्यते। अतः संस्कृतभाषायां कम्प्यूटर् इति शब्दकृते सङ्गणकशब्दः प्रयुज्यते। आधुनिकेषु आविष्कारेषु सङ्गणकस्य विशिष्टं महत्त्वं वर्तते। आधुनिकयुगः सङ्गणकयुगः इति निगद्यते। सङ्गणकेन मानवजीवने नवीना क्रान्तिः विहिता। सङ्गणकस्य यादृशी तीव्रा प्रगतिः संलक्ष्यते, न तादृशी प्रगतिः अन्यस्याः कस्यापि अपि क्रान्तेः संलक्ष्यते। प्रारम्भकाले अस्य उपयोगः केवलं गणनाकार्ये समभवत्, परन्तु साम्प्रतम् अस्योपयोगः प्रायः सर्वेषु कार्येषु अनिवार्यतां धत्ते। इदानीं प्रथमसङ्गणकयन्त्रं प्रस्तूयते। साम्प्रतं सङ्गणकस्य उपयोगो यन्त्राणां नैके कार्याणि विधीयन्ते। एवमेव सङ्गणकस्य बीमा शेयर प्रभृतिषु उद्योगेषु, शिक्षाक्षेत्रे, मनोरञ्जनविधौ, ललितकलाकार्यकलापे महत्त्वपूर्णा भूमिका वर्तते। सर्वप्रथमं सांख्यिकीसङ्गणकस्य निर्माणं पेन्सिल्वालिया इति विश्वविद्यालये अभवन्। तदा एतस्य भारः 30 टन् परिमितम् अस्ति। साम्प्रतं सङ्गणकः अतिद्रुतगत्या विकासं कुर्वन्
लोकस्य उपयोगितां साधयति। आकारप्रकारदृष्ट्या कार्यक्षमतां च आश्रित्य आकारः चतुर्वर्गेषु विभाज्यते। मेन फ्रेम संगणकयन्त्रं, मिनी संगणकयन्त्रं, माइक्रो संगणकयन्त्रं, सुपर संगणकयन्त्रं च। संगणकयन्त्रं द्विधा विभज्यते। हार्डवेयर संस्कृते यन्त्रांशः, सॉफ्टवेयर संस्कृते तन्त्रांशः। संगणकयन्त्रेण सर्वसूचनान् केवलं द्विमानीयसङ्ख्यारूपे संरक्ष्यते। 0, 1, 0, 1। एका द्विमानीयगणना ये 0, 1, 0, 1 स्तः बिट् इति कथ्यते। अथ च अष्टखण्ड बिट् रूपम् एकं बाइट् इति कथ्यते। संगणकयन्त्रम् अथ च समस्तोपकरणानां संयोजनं हार्डवेयर यन्त्रांशः इति कथ्यते। हार्डवेयर यन्त्रांशः यथा CD DVD, मुद्रकः, कीबोर्ड, मॉडेम, लाइट पेन, पेन ड्राइव इति वर्तन्ते। सॉफ्टवेयर तन्त्रांशः यत्र निर्देशनानां समुच्चयः अस्ति, येषाम् उपयोगः संगणकयन्त्रं कार्यकाले अनुसरति। ये प्रतीकपटले दृश्यन्ते ते सर्वे सॉफ्टवेयर तन्त्रांशः इति कथ्यन्ते। संगणकयन्त्रे सॉफ्टवेयर तन्त्रांशः एतादृशी योजना वर्तते यानि वयं विभिन्नकार्याणि सम्पाद्यन्ते। एष तन्त्रांशः द्विप्रकारकः वर्तते: अनुप्रयोगतन्त्रांशः, संविधातन्त्रांशश्च। अनुप्रयोगतन्त्रांशः वस्तुतः निर्देशानि वर्तन्ते यैः प्रयोक्ता संगणकयन्त्रे कश्चित् विशिष्टकार्येषु सम्पाद्यन्ते। यानि तन्त्राणि संगणकहार्डवेयर यन्त्रांशः इत्यनेन साक्षात् सम्बन्धेन प्रत्याहरन्ति संविधातन्त्रांशः कथ्यते। संगणकयन्त्रे त्रयः प्रभागान् मिलित्वा निर्मितोऽस्ति: निविष्टोपकरण, क्रियान्वयोपकरण, परिणामप्रदात्रोपकरणानि च। यथा ट्रैक्टर चालनाय डीजल पेट्रोल वा इत्यस्य आवश्यकता वर्तते, तथैव संगणकयन्त्राय एतेषाम् उपकरणानाम् आवश्यकता वर्तन्ते। ये निर्दिष्टानाम् अन्तर्स्थापितं कुर्वन्ति, निर्देशाः, सूचना च दास्यन्ति, यैः संगणकयन्त्रः कार्याणि सम्पाद्यन्ते। यन्त्राणि ये संगणकयन्त्रेषु निर्दिष्टानाम् अन्तर्स्थापितं कुर्वन्ति, निर्देशाः, सूचना च दास्यन्ति, ते निविष्टयन्त्राणि कथ्यन्ते। यथा माइक्रोसॉफ्ट वर्ड, ओपन ऑफिस ड्रॉ च अनुप्रयोगतन्त्रांशस्योदाहरणं स्तः। यथा मस्तिष्कः महत्त्वपूर्णसूचनायाः संरक्षणे साहाय्यं करोति, तथैव संगणकयन्त्रेण सूचनायाः संरक्षणं भूयते। एतत् संरक्षणमेव संगणकयन्त्रस्य स्मृतिः इति कथ्यते। संगणकयन्त्रे द्वे स्मृतिः स्तः: प्राथमिकस्मृतिः अथवा मुख्यस्मृतिः, द्वितीयकस्मृतिः। प्राथमिकस्मृतिः मुख्यस्मृतिः वा अतिद्रुता भवति। एषा अभिस्मृतिः अथवा अनियत अभिगम स्मृतिः कथ्यते। संगणकयन्त्रस्य कार्यतीव्रता अभिस्मृत्याश्रिता भवति। सूचनाः, निर्देशाश्च संरक्षणं मुख्यस्मृतौ भवति, यैः संगणकयन्त्रस्य मस्तिष्के अथवा CPU यन्त्रे प्रधानसंसाधनाङ्गे परिणामरूपं पुनः प्राप्तुं शक्यन्ते। संगणकस्य विज्ञानस्य विविधकार्यक्षेत्राणि सन्ति। संगणकीयकार्यक्षेत्रस्य बहूनि क्षेत्राणि सन्ति, परन्तु कार्यदृष्ट्या संगणकविज्ञाने निम्नाङ्कितचत्वारि प्रधानक्षेत्राणि वर्तन्ते। संगणकस्य सिद्धान्तः: कलनप्रक्रिया एवं दत्तांशस्य संरचना, संगणकविधिलेखनम् एवं संगणकरचनात्मकविधिलेखनप्रक्रिया, संगणकीय अवयवाः तथा संगणकशिल्पम्। संगणकीयकार्यक्षेत्रे निम्नलिखितानि उपविषयाणि सन्ति। यत्र संगणकविज्ञाने जनाः सततरूपैः कार्येषु सन्नद्धाः, तत्र तन्त्रांश अभियान्त्रिकी, कृत्रिमबुद्धिमत्ता,
यथा आर्टिफिशियल इंटेलिजेंस, संगणकीय तंत्रजालम एवं संप्रेषणम, दत्तांश निधि प्रणाली, समानांतर संगणनम, वितरत संगणनम, संगणक मानव वार्ता, संगणकीय चित्रकला परिचालन प्रणाली, संख्यात्मक प्रतीकात्मक संगणनम। वैज्ञानिक शोधकार्येषु संगणकानां महत्वपूर्णं योगदानं वर्तते। वैज्ञानिकं शोधकार्यं निरन्तरं प्रसरति। तत्र गणनायां जटिलतायाः संगणकमाध्यमेन समाधानं भवति। भौतिकविज्ञाने, रसायनविज्ञाने, खगोलविज्ञाने, भूगर्भविज्ञाने, गणितशास्त्रे, कृषिविज्ञानादिषु च संगणकस्य प्रयोगेण महती प्रगतिः संलक्ष्यते। भैषज्यविज्ञाने, सामाजिकविज्ञाने, मानवशास्त्रादीनां शोधकार्येषु संगणकस्य उपयोगः प्रतिदिनं वर्धते। संगणकमाध्यमेन विशालभवनानां, सेतूनां, वायुयानानाम् आदर्शचित्रं सारल्येन प्रस्तूयन्ते। ललितकलाक्षेत्रेऽपि संगणको नूतनां सम्भावनां जागरयति। संगणकः संगतिप्रक्रियायां मूर्तिनिर्माणोऽपि विविधं साहाय्यम् आचरति। क्रीडाक्षेत्रे संगणको नूतनां सम्भावनां प्रस्तौति। विविधक्रीडानां सजीवं प्रसारणं संगणकमाध्यमेन सम्भाव्यते। चिकित्साक्षेत्रे संगणकानाम् उपयोगो महत्वपूर्णां भूमिकां निर्वहति। आतुराणां परीक्षणम् उपचारे क्रिययैव सह शल्यक्रियापि संगणकानां प्रयोगेण अनुष्ठीयते। मस्तिष्कस्य चित्रनिर्माणे बहुपद्धतिः प्रयुज्यते। व्यापारक्षेत्रेऽपि संगणकानाम् उपयोगः प्रतिपलं वर्धते। कार्मिकवेतनगणना, कार्मिकप्रबन्धनं, भाण्डारगृहनियन्त्रणं संगणकमाध्यमेन सम्पाद्यते। व्यापारिकसंस्थानाम् आयव्ययादि संकलनं, दैनिकवेतनगणनादिकं, वार्षिकवेतननिर्धारणादिकं च संगणकमाध्यमेन सारल्यं भजते। संगणकस्य प्रयोगेण प्रबन्धनव्यवस्था अतीव सरला सञ्जाता। साम्प्रतं संगणकस्य प्रयोगो वित्तीयसंस्थानां कृते बीमा, शेयर प्रभृति कार्येषु अनिवार्यत्वं भजते। बैंक प्रभृतिषु उपभोक्तॄणां संख्या प्रतिदिनं वर्धते। अतः वित्तप्रबन्धने काठिन्यम् अनुभूयते। तस्य निराकरणार्थं संगणकस्य उपयोगः आवश्यको भवति। औद्योगिकप्रतिष्ठानेषु संगणकानां प्रयोगेण उत्पादनवृत्तं, यन्त्रसञ्चालनं, वस्तूनां गुणवत्तानिर्धारणं सरलं भवति। संगणकानाम् उपयोगेन एकस्मिन्नेव स्थाने स्थित्वा सर्वस्य यन्त्रजातस्य सञ्चालनं, नियन्त्रणं च सम्भवति। अन्तरिक्षप्रौद्योगिकीक्षेत्रे यादृशी प्रगतिः संलक्ष्यते सा संगणकप्रयोगेण असम्भवापि सम्भवा सञ्जाता। अन्तरिक्षयानानां प्रेक्षणं, नियन्त्रणं, सूचनासङ्कलनं, तद्विश्लेषणं च संगणकस्य प्रयोगेणैव सम्भवो अभूत्। भूगर्भविज्ञाने, खनिजविज्ञाने, ऋतुविज्ञाने च प्राप्तसामग्रीविश्लेषणेन बहुविधाः नूतनाः रूपाः प्राप्यन्ते। यातायातक्षेत्रेऽपि संगणकानाम् उपयोगो बहुमूल्यं सिद्ध्यति। रेलयानेषु आरक्षणव्यवस्था, यानानां सञ्चालनादिकं च भवति। एकस्थानतः एव सर्वोऽपि यात्राकार्यक्रमः आरक्षणपद्धत्या सम्भाव्यते। दूरसञ्चारक्षेत्रे संगणकानां प्रयोगेण महत्परिवर्तनं संलक्ष्यते। साम्प्रतं भारते सर्वापि दूरभाषासञ्चारव्यवस्था संगणकानां माध्यमेनैव विधीयते। अन्तर्जालम्, ईमेल्, ई-कामर्स् प्रभृतयः संगणकस्य प्रयोगेण नूतनां क्रान्तिं विदधाति। शिक्षायां संगणकस्य प्रयोगः। इदानीं शिक्षाक्षेत्रे संगणकानां बहुविधा उपयोगिता। संगणकानां साहाय्येन जटिलसमस्यानां निराकरणं सरलतया सम्भवति। प्रशिक्षणकार्येऽपि संगणकानाम् उपयोगो दृश्यते। शोधकार्येऽपि संगणकानाम् उपयोगिता महत्त्वपूर्णा वर्तते। विविधविषयाणां
स्वयं शिक्षणेऽपि सङ्गणकानाम् उपयोगो विधीयते। सर्वमपि पाठ्यं विभज्य सङ्गणके स्थाप्यते, तच्च सर्वं पाठ्यं क्रमशः उपतिष्ठति। एवम् अनेकाः विद्याः सङ्गणकमाध्यमेन शिक्षितुं शक्यन्ते। परीक्षाकार्येषु अपि सङ्गणकाः बहुधा प्रयुज्यन्ते। परीक्षातिथिनिर्धारणं, परीक्षायाः आयोजने, परीक्षापरिणामसङ्गणने, परीक्षापरिणामप्रकाशने च सङ्गणकानां महती भूमिका वर्तते। पुस्तकालयविषयिका सर्वापि सूचना सङ्गणकमाध्यमेन सरलतया प्राप्तुं शक्यते। पुस्तकप्रकाशने, पुस्तकानां व्यवसाये च सङ्गणकानाम् उपयोगो महत्सौविध्यं विदधाति। अन्तर्जाले पुस्तकप्रकाशनेन पुस्तकानाम् उपलब्धौ सौविध्यं भविष्यति। अन्तर्जालमाध्यमेन ई-सामग्रीरूपेण पुस्तकं प्राप्तुं शक्यते। विद्यार्थी सङ्गणकयोः मध्ये वाक्यैः, चित्रैः, ध्वनिना, चलच्चित्रैः च माध्यमैः परिसंवादं कर्तुं शक्यन्ते। आधुनिकशिक्षणे प्रमुखतः 4 प्रकारकैः सङ्गणका अनुप्रयोगाः वर्तन्ते। सङ्गणकाधारितसाहाय्यानुप्रयोगः, सङ्गणक आधारितव्यवस्थापनसूचना, सङ्गणक आधारितसञ्चारमध्यस्थतायाः सञ्चरणं, सङ्गणक आधारितमल्टीमीडिया। सङ्गणक आधारितसाहाय्यानुप्रयोगाः इति वर्तन्ते। सङ्गणकाधारितसाहाय्यानुप्रयोगान्तर्गते सङ्गणकीयक्रीडा अनुप्रयोगाः, समस्यानिदानानि, प्रशिक्षणानाम् अनुप्रयोगैः विद्यार्थीनां मार्गदर्शनं वर्तन्ते। सङ्गणक आधारितव्यवस्थापनसूचना। अस्मिन् प्रभागे सङ्गणक आधारितव्यवस्थापनसूचना, तत्र छात्रसम्बन्धिविवरणानां सङ्ग्रहणं भवति। विद्यार्थीनां सर्वप्रकारकैः प्रवेशपरीक्षा, सामग्रीवितरणानि इत्यादयः दत्तांशनिधेः संरक्षणं तथा अनुप्रयोगैः तेषां सञ्चालनानि भवन्ति। सङ्गणक आधारितसञ्चारमध्यस्थतायाः सञ्चरणं शिक्षणस्य तृतीयः अत्यन्तमहत्त्वपूर्णः प्रभागः वर्तते, यस्य अन्तर्गते ईमेल्, ई-कान्फ्रेन्स्, ई-बुलेटिन् बोर्ड्, ई-प्रमाणपत्रं, परीक्षापरिणामानि, प्रवेशसूचनाः इत्यादयः सन्ति। अस्मिन् प्रविधौ दूरस्थछात्रेभ्यः सम्पर्कसाधनाय सङ्गणकस्य प्रयोगः छात्रशिक्षकयोः कृते अत्यन्तं महत्त्वपूर्णं वर्तते। यया छात्रशिक्षकयोः सम्बन्धः पूर्ववत् गुरुशिष्यपरम्परानुसारैः भवति। सङ्गणकीय आधारितमल्टीमीडिया। सङ्गणक आधारितमल्टीमीडिया अन्तिमः चतुर्थः प्रभागः सर्वमहत्त्वपूर्णः इति मन्यन्ते। दृश्यश्रव्यशिक्षणसामग्री, ई-सामग्री, अन्यस्रोतानि सन्ति। एतैः सङ्गणकेन विभिन्नोपकरणानां योजयित्वा छात्रान् सम्पूर्ण अध्ययनसामग्री प्रदातुं शक्यन्ते। अनेन प्रकारेण विभिन्न नूतन अनुप्रयोगान् विकासाय छात्रान् शिक्षणसत्रान् च प्रभावशाली निर्मातुं शक्यन्ते। सङ्गणकदृष्ट्या संस्कृतभाषायाः वैशिष्ट्यं। सङ्गणकदृष्ट्या संस्कृतभाषायां बहवः विशिष्टाः गुणाः सन्ति, ये संस्कृतस्य सङ्गणक उपयोगित्वं साधयन्ति। न कस्यामपि भाषायां सङ्गणकदृष्ट्या अपेक्षिता एते गुणाः उपलभ्यन्ते। अद्यत्वे सर्वस्मिन् जगति सङ्गणकः सर्वकार्यसिद्धये उपयुज्यते, प्रयुज्यते च। संस्कृतभाषा सङ्गणकस्य उपयोगेन कथं प्रचारं प्रसारं च लभेत, इयं देवभाषा कथं सङ्गणककृते उपयुक्ता प्रयुक्ता च भवेत्, कथं संस्कृतभाषायाः लेखने, पठने, पाठने, शिक्षणकार्ये च प्रयोगः सङ्गणकमाध्यमेन सिद्ध्येत्। संस्कृते सङ्गणके च सम्बन्धः स्थापितः स्यात्, यथा शोधकार्यादिकं सङ्गणकमाध्यमेन प्रवर्तितं स्यात्। वस्तुतः भाषादृष्ट्या विचारणीयानि विषयाणि एतान्येव अत्र समासतो विवेच्यते, विव्रियते च। संस्कृतभाषा सङ्गणकस्य कृते सर्वोत्तमा वर्तते। सङ्गणके
कृत्रिमबुद्धिमत्तायाः परिवर्धनाय संस्कृतम् उपयोगी अस्ति। एतादृशी संकल्पना बहुधा पाश्चात्यवैज्ञानिकाः प्रकटिताः। संस्कृतस्य अक्षरसमाम्नायः, स्वरव्यञ्जनानां वर्गीकरणं, कारकनियमाः, सन्धिनियमाः, शब्दरूपनिर्माणविधिः, धातुरूपनिर्माणविधिः, समास तद्धित कृतप्रत्ययादयः सर्वाण्यपि कार्याणि वैज्ञानिकदृष्ट्या पूर्णतया नियम सुसम्बद्धो वैतानिकं च वर्तते। संस्कृते पाणिनीयं व्याकरणं गौरवभूतं। वस्तुतः ईदृशं व्यवस्थितव्याकरणं संसारे कस्या अपि भाषाया न वर्तते। एतत् सर्वथा वैज्ञानिकं संगणकोपयोगी च वर्तते। अत्र सर्वमपि विषयजातं नियमबद्धं वर्तते। संस्कृतव्याकरणे प्रत्याहारकूटशब्दानां, पारिभाषिकशब्दानां, लौकिकन्यायानां च बहुबाहुल्यं वर्तते। कूटशब्दनिर्माणेऽपि संस्कृतस्य अव्याहता गतिः। संगणके यद् ऑब्जेक्ट ओरिएंटेड प्रोग्रामिंग ऊप्स् सः तादृशी संकल्पनाधारेण संरचिता इति मे मतिः। संस्कृते समृद्धं विपुलशब्दराशेः साहित्यं वर्तते। वेदांगानाम्, उपनिषदां, पुराणानां, रामायणमहाभारतयोः, महाकाव्य, खण्डकाव्य, गद्यकाव्य, रूपकाणां विशालशब्दराशेः भाषासाहित्यानि सर्वेपि विज्ञानसम्बद्धाः ग्रन्थाः उपलभ्यन्ते। नूतनशब्दनिर्माणविधौ संस्कृतम् अतीव उपयोगी वर्तते। सम्प्रेषणसमये एकैकस्य धातोः शतशः शब्दानां विविध अर्थेषु निर्माणानां क्षमता च वर्तते। संस्कृतभाषा विश्वस्य सर्वासां भाषाणाम् आधारभूता वर्तते इति विदुषां मतिः। भारोपीयभाषासु अपि संस्कृतशब्दानां बाहुल्यं वर्तते। यदि संस्कृतभाषायाः संगणकस्य कृते समायोजनं स्यात् तर्हि सर्वासामपि भारतीयानां भाषाणां विकासः उद्धारो भविष्यति। त एव कूटशब्दाः तत्रापि कार्यकरणे समर्थाः भविष्यन्ति। इदानीं संगणकीय संस्कृतभाषाप्रौद्योगिकी इति विषये किञ्चित् चिन्तयामः। संगणकस्य अन्तर्जालस्य च आविष्कारेण भाषाविज्ञानस्य क्षेत्रे बहुपरिवर्तनं सञ्जातं। काचित् भाषां संगणकेन सह योजनेन भाषाप्रौद्योगिकी अस्याः संकल्पनायाः प्रादुर्भूता। द्वितीयविश्वयुद्धसमये अस्याः संकल्पनायाः बीजं प्रस्फुटितं यद् संगणकः भाषाविषयकनियमज्ञानेन भाषाविश्लेषणस्य कार्याणामपि कर्तुं शक्यते। भाषिकसम्प्रेषणपरिप्रेक्ष्ये उद्यमाः बभूवुः, येषु प्राकृतिकभाषासंसाधनपरिप्रेक्ष्येषु सञ्चालिताः कार्याणि सन्ति। यन्त्रानुवादः, वाक्येषु व्याकरणीयसंरचना, कोशनिर्माणं, वर्तनीपरीक्षणं, वाक्संसाधनं, OCR, OMR, लिपिपरिवर्तनं, पदविच्छेदनम् इत्यादयः। एतानि कार्याणि संगणकमाध्यमेन सञ्चालनेन बहुभाषिकसमस्यानि वर्तयति। संस्कृतं संगणकोपयोगी कर्तुं बहवः कार्याणि सञ्चालितानि सन्ति, यथा वाक्यव्यवहाराणि, सम्भाषणप्रक्रिया, संवादप्रक्रिया। सामाजिकव्यवहाराय गूगल् ग्रुप्स्, ई-पत्रिका, सामाजिकसंगणकीयसम्पर्काणि यथा फेस्बुक्, ट्विटर्, यूट्यूब् इत्यादिषु संस्कृतभाषायाः प्रयोगाः वर्तन्ते। ई-अध्यापनं, ई-पाठ्यसामग्री, बहुमाध्यमिकभाषासंसाधिनी, दृश्यश्रव्यसामग्री च वर्तन्ते। प्राच्यग्रन्थानाम् अन्तर्जाले व्यवस्थापनं, OCR, OMR इत्येतयोः प्रयोगैः लिपिपरिवर्तनं। नैके अतिप्राच्य पाण्डुलिपीनां, विविधभोजपत्राणाम्, अन्यग्रन्थानां संगणकीयसंशोधन अनन्तरम् अन्तर्जाले व्यवस्थापनं। पाणिनीयनियमानां विविधवर्गविभक्तं संगणकीकरणं, यथा कारकनियमाः,
सन्धिनियमाः, शब्दरूपनिर्माणविधिः, धातुरूपनिर्माणविधिः, समासनियमाः, तस्य निर्मापकाः, कृत्तद्धितप्रत्ययनियमाः इत्यादयः सन्ति। अथ च संस्कृतपदकोशनिर्माणम्। वस्तुतः सङ्गणकसम्बद्धा अन्तर्जालप्रणाली महासागरवत् वर्तते। अथ च सर्वस्मिन् जगति यत्किञ्चित् ज्ञानविकर्मं शोधसम्बद्धं कार्यजातं च वर्तते तत्सर्वम् एकत्रैव प्राप्तुं शक्यन्ते। एवं सुकरम् एतद् वक्तुं यत् साम्प्रतं सङ्गणकस्य उपयोगिता बहुविधा वर्तते। उन्नत्यै, प्रगत्यै, विकासाय च सङ्गणकानाम् उपयोगः अत्यावश्यकः। सङ्गणकः सञ्चारजालञ्च उच्चसामाजिक आर्थिकमूल्यैः सह समाजस्य प्रमुखाधारितसंरचनायाः स्वास्थ्य, वित्त, परिवहन, शिक्षा, यातायात इत्यादयः रूपे बहवः महत्त्वपूर्णसेवानां सम्यग् रूपेण सञ्चालने योगदानं प्रददति इति। भवन्तः इदानीं सङ्गणकस्य संक्षिप्तपरिचयः अस्मिन् प्रभागे प्राप्तवन्तः। पूर्वस्मिन् पाठे भवन्तः निबन्धस्य स्वरूपं, तस्य भाषाशैलीं च ज्ञातवन्तः। वर्णनात्मकनिबन्धे पर्यावरणस्य विज्ञानम् इति विषयकं निबन्धम् अपि पठितवन्तः। धन्यवादः।